अथ श्री अष्टलक्ष्मी स्तुतिः। रथमध्याम् अश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथ्वीगर्भसमुद्भिन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधि यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ति च सन्तान लक्ष्मीं देवीं नमाम्यहम्। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम्। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम्। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहार स्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। रथमध्याम् अश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथ्वीगर्भसमुद्भिन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधि यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ति च सन्तान लक्ष्मीं देवीं नमाम्यहम्। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम्। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम्। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहार स्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। रथमध्याम् अश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथ्वीगर्भसमुद्भिन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधि। यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहं। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ति च सन्तान लक्ष्मीं देवीं नमाम्यहं। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहं। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहं। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहार स्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। रथमध्याम् अश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथ्वीगर्भसमुद्भिन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधि। यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ति च सन्तान लक्ष्मीं देवीं नमाम्यहम्। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम्। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम्। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहार स्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। रथमध्याम् अश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथ्वीगर्भसमुद्भिन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधि। यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ति च सन्तान लक्ष्मीं देवीं नमाम्यहम्। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम्। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम्। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहार स्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। रथमध्याम् अश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथ्वीगर्भसमुद्भिन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधि यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ती च सन्तान लक्ष्मीं देवीं नमाम्यहम्। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम्। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम्। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहार स्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। रथमध्याम् अश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथ्वीगर्भसमुद्भिन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधि यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ती च सन्तान लक्ष्मीं देवीं नमाम्यहम्। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम्। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम्। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहार स्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। रथमध्याम् अश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहं। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहं। पृथिवीगर्भसमुद्भिन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहं। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधिः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहं। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ति च सन्तान लक्ष्मीं देवीं नमाम्यहं। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहं। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहं। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहार स्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। रथमध्याम् अश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथिवीगर्भसमुद्भिन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधिः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ति च सन्तान लक्ष्मीं देवीं नमाम्यहम्। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम्। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम्। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहार स्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। रथमध्याम् अश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथिवीगर्भसमुद्भिन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधिः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ति च सन्तानलक्ष्मीं देवीं नमाम्यहं। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहं। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहं। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहार स्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। रथमध्याम् अश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथिवीगर्भसमुद्भिन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधिः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ति च सन्तानलक्ष्मीं देवीं नमाम्यहम्। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम्। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम्। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहार स्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्।